శ్రీ మహాగణాధిపతియే నమ నమః నమ మాత్రే నమ శ్రీ మహాసరస్వత్య మూకపంచసతి పాదారవింద శతకంలోని ఒకటి నుంచి పది శ్లోకాలు ఉత్సవ రాగం ఆ శ్లోకాలని మనం గత వీడియోలో నేర్చుకున్నాము ఈ వీడియోలో మనము పదకొండవ శ్లోకం నుంచి ఇరవై శ్లోకం వరకు కేదార రాగం శ్లోకాలని ఆడియో రూపేణ వీడియో రూపేణ నేర్చుకుందాము పదకొండవ శ్లోకం నుంచి ఇరవై శ్లోకం వరకు కేదార గౌళ రాగం కేదారగౌళరాగం न्ति मध्ये खरुचि झरी गाङ्गपयसा जगत्राणं कर्तुं मम जननिकामाक्षि नियतम् तपश्चर्यां धत्ते तव चरणिपाथोजयुगळी तुलाकोटिद्वन्त्व भणितफणिताभीतिवचसो विनम्रं कामाक्ष्या विसृमरमः पाटलितयोः क्षणम् विन्यासेन क्षपिततमः सोर्मे ललितयोः यान्मोथानम् पुरहरपुरन्ध्रीचरणयोः भवानी दृह्येता

ीरासोणाङ्कम् वहति वपुरेणाङ्कलिका पवित्री कुर्युन्नः वदतलभुवः पाटलरुचः परागास्ते पापप्रशमनधुरिणा परशिव णं लब्धुं येषां निजशिरसिकामाक्षि विवसा बलन्तो ह्यन्तन्वन्त्यः अहमहमिकां माधवमुखाः बलाकामालाभिर्न खरुचि मयिभिः परिवृते विनम्रस्वर्णाी विकच कचकालाम्बुदकुले स्फुरन्तः कामाक्षि स्फुटदलितबन्धुकसुहृद तटिल्लेखायन् चरणपाथोज किरणा सरागः सद्विषः प्रसृमरसरोजे प्रतिदिनम् निसर्गादाक्राम विबुधजनमूर्थानमधिकम् कथं कारम् वसता नतानां कामाक्षि प्रकटयति कैवल्यसरणि जपालक्ष्मी सोणो जनित परमज्ञानलहरी पिता सव्यासङ्गो विफलित जगज्जाद्यगरिमा मनःपूर्वाद्रिं मे तिलकयतु कामाक्षितरसा तमस्काण्डद्रोहि तव नमस्कुर्मः प्रेम् खन् मणिकटकनीलोपलमहः पयोधौरिं खद्भिः नखकिरणफेनैतवळिते स्फुटं कुर्वाणाया प्रबल चलदौर्वान्नलशिखा पितर्कं कामाक्ष्या चरणयो चरणयोः शिवेपासाये तमलघ्नि तमः धिनाधिशायेतां मम हृदय बाधोज विपिने न भोमा सायेतां सरसकविता श्रुतकिरणौ देवि चरणौ निषिक्तम् श्रुत्यन्ते नयनमिव सदृतरुचिरै समये जुष्टम् शुद्धैरधरमिव रम्यै द्विजगणैः

ఆడియో రూపంగా చేయడం జరిగిందండి ఈ ఆడియో ఈ వీడియో మీకు నచ్చినట్లయితే షేర్ చెయ్యండి సబ్స్క్రైబ్ చెయ్యండి లైక్ చెయ్యండి మీకు తెలిసిన వారికి కూడా ఈ వీడియోని ఫార్వర్డ్ చెయ్యండి అందరికీ ధన్యవాదములు